हरि ओं नमस्कारः आरो सूर्य श्रोतॄणां कृते स्वागतं सर्वेभ्यः नमः। वयं श्रीमदरविन्दस्य जीवनं जानन्तः तत्र गच्छन्तः स्मः। अत्र वयं गत सप्ताहे पठितवन्तः ज्ञातवन्तः तत्र कारागारे तस्य जीवनस्य भागद्वयं समाप्तं। तृतीयः भागः इत्युक्ते अत्र न्यायालयः आगतः अस्ति। न्यायालये कथमस्ति, सर्वकारपरतया ज्ञातन् महाभागः प्रमुखन्यायवादी, तत्र श्रीमदरविन्दस्य परतया तत्र चित्तरञ्जनदासः इति कश्चन प्रमुखः न्यायवादी। तयोः वादस्य किञ्चित् तत् ते आङ्ग्लेयानां तदा अरविन्दस्य उपरि तेषाम् आरोपणं किम् इति, तस्य कथं तत्र चित्तरञ्जनदासः तत्र सानुकूलं कृतवान् इति वयं पश्यामः अस्मिन्। अत्र नाप्तनः वदति स्म, तत्र चन्द्रनगर पालकगृहे स्फोटकानां निर्माणम् एते कुर्वन्ति, तत्र स्फोटकानि तत्र क्षिप्तवन्तः, तत्र राज्याधिकारिणः प्रवाससमये तस्य रैल्यानं नाशितवन्तः, ढाका जनपदे न्यायाधीशे अटिन् तस्मिन् भुशुण्डी प्रयोगमपि कृतवन्तः, तत्र किङ्ग्स्फर्ड् इति न्यायवादी इति तत्र न्यायवादिनं मारयितुं खुदीराम्बोसः इति प्रफुल्ल चाक्कयः इति च ते प्रयत्नं कृतवन्तः। राज्यशासनविरुद्धं स्फोटकानि निर्मितवन्तः। एतौ द्वौ तस्मिन् तत्र भागं स्वीकृतवन्तौ इति कौ द्वौ इत्युक्ते खुदीराम्बोस् इति प्रफुल्ल चाकः इति एते तत्र कृतवन्तः। सत्येन्द्रबोसः तत्र एतयोः मध्ये आगतवान् इति तं घातितवन्तौ इति तौ कारागारे एव आत्माहुतिं कृतवन्तौ। एतम् अभियोगं सर्वमपि परिशील्य एतत् वस्तुतः न्यायाधीशः अधस्तनन्यायालये एतत् निश्चयमपि कृतवन्तः। अतः तेषां विषये तौ कारागारे एव आत्माहुतिं कृतवन्तौ इति एतत् अभियोगं प्रमाणीकर्तुं 400 पृष्ठात्मकं न्यायनिर्णयः अधस्तन न्यायालये समर्पितवन्तः। प्रायः 500 वस्तूनि, स्फोटकानि, भुशुण्डयः, द्रावकाः, मादकद्रव्याणि इत्यादीनि अत्र पञ्जीकृतानि इत्युक्ते तत्र कोर्ट् मध्ये न्यायालये समर्पितवन्तः इति। अधस्तन न्यायालये 222 साक्षिणः विचारितः। अत्र तत्र 206 जनाः प्रामाणिकत्वेन विचारिताः इत्यादिकं सर्वमपि नाप्तनस्य वादः आसीत्। तर्हि भवतः परतया केऽपि वादं कर्तुं अस्ति वा, कोऽपि अस्ति वा इति यदा प्रश्नः अस्ति, तदा स्वयं चित्तरञ्जनदासः एव अग्रे आगतवान्, प्रमुखः। वस्तुतः चरित्रपुटे एषः महोदयः अपि स्थितवान् एव, यतः तत्र अरविन्दं रक्षितवान् इति कारणात्। तत्र अपराधी निरपराधी किमपि भवतु, न्यायालये तस्य निरूपणं तु भवेदेव किल। अतः तर्हि चित्तरञ्जनदासः तु एते राजद्रोहं कृतवन्तः, राजद्रोहिणः इत्यादि निर्णयं न्यायवादी न करोति, अतः सः कुर्वन्नस्ति। अतः तावता न्यायनिर्णयः न भवति इति तस्य नर्तनस्य विवाद एते खण्डयन्तः सन्ति। तर्हि तस्य सर्वकार यन्त्राङ्गम् इत्युक्ते सर्वकारस्य तत्र प्रशान्तता निमित्तं भवान् एतेषां तत्र उचितं दण्डनं ददातु इति अपि नर्तनः वदति। परन्तु सर्वकारस्य कार्यं सर्वकारः करोति, न्यायालये केवलम् एतेषाम् उपरि आरोपणस्य विषये साधु असाधु एव द्रष्टव्यमस्ति
इति एतत् यदा वयं जानीमः तदा द्वयोः मध्ये प्रचलति स्म वादः। तर्हि तत्र अस्तु 5,000 किं तत्र किमस्ति इत्युक्ते सर्वाणि अपि केवलं दिनपत्रिकासु वार्तापत्रिकासु आगताः एव वार्ताः। किन्तु एकमेव प्रसिद्धं वदन्ति अरविन्दः तस्य पत्न्यै लिखितं पत्रं। तत्रापि किं वदन् अस्ति इत्युक्ते वयं वस्तुतः पूर्वं तदपि वयं दृष्टवन्तः। तत्र तस्य देशभक्तिविषयं वदन् अस्ति जनानां कृते देशभक्तिः यथा वर्धेत तदर्थं तस्य भाषणं वा तस्य वचनानि वा आसन्। सः देशभक्तिबोधनं कुत्र दोषः अस्ति इति वदति। तर्हि देशभक्तिः एव न तत्र सर्वकारस्य विरुद्धं जनान् सर्वकारं प्रतिरोधं कर्तुं जनान् प्रोत्साहयन् अस्ति इति न तत्र नर्तनस्य वादः। चित्तरञ्जनदासः तत् खण्डयति। तत्र देशभक्तिः यदि न भवति प्रजासु तत्र तेषां देशस्य एव हानिः भवति। अतः तत् सर्वेपि देशस्य विषये चिन्तयन्तु, स्वराज्यस्य विषये चिन्तयन्तु इति एव तत्र पत्रेषु सर्वत्रापि अस्ति। अतः एतद् विषये तत्र विशेषरूपेण बलात् किमपि आरोपयन्तः सन्ति। तस्य लेखनेषु प्रजाप्यः देशभक्तिं केवलं पाठितवान्, एषः अपराधः इति कस्मिन् न्यायशास्त्रे अस्ति? प्रजासु देशभक्तिकल्पनं राजद्रोहकार्यं कथं भवति? अतः अत्र तत् भिन्नं सर्वकारविरुद्धं यदि जनान् प्रोत्साहयति इति तु तदपि भिन्नं किल। ते द्वे अपि समाने कथं भवतः? द्वे अपि भिन्ने एव। देशभक्तिं कल्पयित्वा प्रजाः स्वकर्तव्यं यथा न विस्मरेयुः तथा देशस्य अभिवृद्ध्यर्थं श्रेयसे आत्मवञ्चनं विना कार्यं कुर्वन्तु इति कथनमेव भवति। देशसौभाग्यं वर्धताम् इति प्रोत्साहितं भवति। देशस्य द्रोहः इति अत्र किमस्ति? अत्र स्वविनयम् अहम् इत्थम् अत्र तस्य अरविन्दस्य व्यक्तित्वविषये अपि किञ्चित् वदन् अत्र चित्तरञ्जनदासः अत्यन्त आदरेण विनयेन अहम् इत्थं निवेदयामि इति वदन् अस्ति। यत् अत्र समर्पितं किमपि पत्रं श्रीमद् अरविन्दं वा तस्य अनुयायिनं वा दोषिणं कर्तुं न शक्नोति। दोषी इव निश्चेतुं किमपि पत्रम् अत्र निश्चयः तस्मिन् आरोपणं नास्ति इति वदति। अतः पुनः तस्य पत्न्याः लेखनस्य विषयं ते आनीतवन्तः। न्यायवादी भारतीयानाम् आध्यात्मिकजीवनविषयं न जानाति इति मन्ये इति चित्तरञ्जनदासः वदति स्म। अरविन्दः कश्चन तपस्वी, आध्यात्म अभिवृद्धिं प्राप्तवान्। एतं विषयं कारागारे श्रीमद् अरविन्दं ये दृष्टवन्तः ते सर्वेपि जनाः जानन्ति, वदन्तः अपि सन्ति। सर्वः अरिषड्वर्गाणां वलये बद्धो भवति। कारागृह सदृशात् तस्मात् मुक्तः भूत्वा स्वतन्त्रतया जीवनं यदि कुर्वन्ति चेदेव तस्य मोक्षः भवति इति वस्तुतः भारतीय तत्त्वशास्त्राणि सर्वाणि अपि कथयन्ति। सर्वकारस्य विरोधः कोऽपि अत्र नास्ति। विज्ञाः ब्रिटिश् अधिकारिणः अत्र प्रमताचारेषु कदापि भागं न स्वीकृतवन्तः। नार्टन् महाशयः अपि अद्य सर्वकारम् अपमार्गे नेतुं प्रयत्नं करोति। अयं दुर्भाग्यस्य विषयः अस्ति इति अपि चित्तरञ्जनदासः तत्र उक्तवान्। इतोपि वदति स्म, दम्पत्योः पत्राणि अपि न्यायालये समर्पयन्ति। इत्युक्ते पत्न्यै लिखितं पत्रमपि न्यायालये समर्पणं करोति। अरविन्दः स्वस्य जीवित आशयत्रयं तत्र उल्लेखितवान्। स्वस्य सम्पत् सर्वं वा, सम्पत् वा भवतु, मेधा वा भवतु, ज्ञानं वा भवतु,
किमपि सर्वं देशाय समर्पणीयम् इति। तत्र कः अपराधः अस्ति इति यत् मृणालिनीदेव्याः पत्राणि वयं दृष्टवन्तः, तत्र यत् यदस्ति प्रतिविषयमपि प्रस्तावनं कृत्वा अत्र कः दोषः अस्ति, केवलं निजया आध्यात्मिकया शक्त्या आङ्ग्लाधिकारिणः अङ्गीकारं प्राप्तुं शक्नोमि इति पत्नी कथितवान्। इत्युक्ते अहं भुशुण्डैः अहं किमपि एतत् युद्धं कर्तुं न इच्छामि, केवलं स्वस्य दैवशक्तिविषये एव तत्र पत्रेषु अपि लिखितवान् इति। तेषु तत्र स्फोटकनिर्माणाय उपयुज्यमानानि अस्ति इति वदन्ति, परन्तु तानि कुतः आगतानि, कैः आनीतानि इत्यस्य किमपि प्रमाणं नास्ति इति सर्वमपि उक्तवान्। अत्र तेषां वादः तु तथा अभवत्। अपि च एकस्मिन् गृहमस्ति अरविन्दस्य उद्याने, तत्र भ्रमणाय वीक्षणाय च ये आगच्छन्ति ते कदाचित् तस्मिन् गृहे उपविश्य वार्तालापं वा तत्र भगवद्गीता इत्यादिक पठनं वा कुर्वन्ति। इत्युक्ते तत्र ये अरविन्दं मिलन्ति ते सर्वे अपि देशद्रोहिणः इति यदा आरोपयन्तः सन्ति तस्यापि प्रामाणिकतां दर्शयति चित्तरञ्जन दासः। अतः अत्र इतोपि अग्रे वयं पश्यामः चित्तरञ्जन दासस्य अन्तिमवचनानि न्यायाधीशमुद्दिश्य, तत् अविस्मरणीयाः भवन्ति। तत् वयम् अग्रे चिन्तयामः। जयतु जयतु भारतं, जयतु जयतु संस्कृतम्।